ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं। द्वन्द्वातीतं गगनसदृशं तत्

नमामि परमहंसः इदानीं विज्ञानिनः विषये वदन्नस्ति ज्ञानविज्ञानादीनि श्रीरामकृष्णः नेति नेति एतत् न एतत् न इति मार्गम् अनुसृत्य साक्षात्कारः प्राप्यते यत् तस्य नाम ज्ञानम् इति यः नेति नेतिमार्गमनुसरति सः समाधिं लब्ध्वा आत्मज्ञानं लभते सः ज्ञानी विज्ञानम् इत्युक्ते विशिष्टज्ञानं दुग्धस्य विषये केचन श्रुतवन्तः सन्ति केचन तत् दृष्टवन्तः सन्ति केचन तत् पीतवन्तः सन्ति यः तस्य विषये केवलं श्रुतवान् अस्ति सः अज्ञानी यः तत् दृष्टवान् अस्ति सः ज्ञानी किन्तु यः तत् पीतवान् अस्ति सः विज्ञानी दुग्धस्य विषये विज्ञानिनः विशिष्टं ज्ञानं भवति भगवद्दर्शनप्राप्त्यनन्तरं भक्तः भगवता सह स्वस्य आत्मीयेन सह इव संलपति एषः विज्ञानी इति व्यपदिश्यते आदौ आदौ

त्वया सोपानपङ्क्तिम् आरुह्य गन्तव्यं भवति आरोहणसमये त्वया क्रमशः एकैकं सोपानं पृष्ठतः त्यक्तव्यं भवति सोपानानि अट्टालिका न किन्तु अट्टालिकागमनानन्तरं ज्ञायते यैः इष्टिकासुधा इष्टिकाचूर्णादिवस्तुभिः अट्टालिका निर्मिता अस्ति तैः एव वस्तुभिः सोपानानि अपि निर्मितानि सन्ति इति यत् परब्रह्म तदेव एषः जीवः जगत् च यः आत्मा सः एव पञ्चभूतानि मृत् आत्मनः उद्भूता चेत् सा एतावती घना अस्ति किल इति प्रश्नः उद्भवेत् भगवतः इच्छया सर्वं शक्यते शुक्रशोणिताभ्यां अस्थिमांसादीनाम् उत्पत्तिः न भवति वा समुद्रस्य फेनः कियत् घनरूपेण परिवृत्तः भवति मनः शुद्धमस्ति चेत् दिव्यदृष्टिः लभ्यते प्राणकृष्णं दिव्यदृष्टिः आवश्यकी तव मनः यदा शुद्धं भवति तदा त्वं दिव्यदृष्टिं प्राप्नोषि उदाहरणार्थं कुमारीपूजां स्वीकुरु अहं कुमारीपूजां कृतवान् तस्यां कुमार्यां मानवे विद्यमाना सर्वा अपरिपूर्णता आसी चेदपि ताम भगवती त्वेन अहम् पूजितवान् पुरुषस्य एकस्मिन् पार्श्वे पत्नी सुप्तवती भवति अपरस्मिन् पार्श्वे शिशुः सुप्तवान् भवति मनुष्यः द्वौ अपि कामयते किन्तु विभिन्नभावनाभ्याम् अनेन व्यक्तं भवति यत् सर्वं मनः अवलम्बते इति शुद्धमनसः एका नूतना दृष्टिः जायते सा जायते चेत् एतज्जगत् भगवन्मयं दृश्यते परन्तु तथा भवितुं साधनं करणीयम्